एकादशं रुद्रावतारं नमोऽस्तुते सर्वभक्ताभ्यां बलं ज्ञानप्रदाय च नमोऽस्तुते सर्वभक्तानां क्लेशहरं शुभकार्यकं नमोऽस्तुते नमस्तुभ्यं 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 नमोऽस्तुते एकादशं रुद्रावतारं नमोऽस्तुते इन्द्रियाणां शामकं सूर्यभक्षकः नमोऽस्तुते अनेकरूपं गृहीत्वा देवपूजकः नमोऽस्तुते नमस्तुभ्यं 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 नमोऽस्तुते एकादशं रुद्रावतारं नमोऽस्तुते पीडितानां रक्षकः सशक्तिकरणं नमोऽस्तुते भक्तानां रक्षकः असुरहन्ता नमोऽस्तुते नमस्तुभ्यं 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 नमोऽस्तुते एकादशं रुद्रावतारं नमोऽस्तुते रावणस्य कुलविनाशकः वानरराजः नमोऽस्तुते सर्वव्याधिनाशकः अञ्जनीपुत्रः नमोऽस्तुते नमस्तुभ्यं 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 नमोऽस्तुते एकादशं रुद्रावतारं नमोऽस्तुते लक्ष्मणस्य प्राणरक्षकः चतुर्पक्षीय नमोऽस्तुते अहङ्कारनाशकः वानरप्रमुख नमोऽस्तुते नमस्तुभ्यं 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 नमोऽस्तुते एकादशं रुद्रावतारं नमोऽस्तुते सर्वभक्ताभ्यां बलं ज्ञानप्रदाय च नमोऽस्तुते सर्वभक्तानां क्लेशहरं शुभकार्यकं नमोऽस्तुते नमस्तुभ्यं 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 नमोऽस्तुते एकादशं रुद्रावतारं नमोऽस्तुते इन्द्रियाणां शामकं सूर्यभक्षकः नमोऽस्तुते अनेकरूपं गृहीत्वा देवपूजकः नमोऽस्तुते नमस्तुभ्यं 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 नमोऽस्तुते एकादशं रुद्रावतारं नमोऽस्तुते पीडितानां रक्षकः सशक्तिकरणं नमोऽस्तुते भक्तानां रक्षकः असुरहन्ता नमोऽस्तुते नमस्तुभ्यं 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 नमोऽस्तुते
एकादशं रुद्रावतारं नमोऽस्तु ते। रावणस्य कुलविनाशकः वानरराजः नमोऽस्तु ते। सर्वव्याधिनाशकः अञ्जनीपुत्रः नमोऽस्तु ते। नमस्तुभ्यं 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 नमोऽस्तु ते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तु ते। लक्ष्मणस्य प्राणरक्षकः चतुर्पक्षीय नमोऽस्तु ते। अहङ्कारनाशकः वानरप्रमुख नमोऽस्तु ते। नमस्तुभ्यं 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 नमोऽस्तु ते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तु ते। सर्वभक्ताभ्यां बलं ज्ञानप्रदाय च नमोऽस्तु ते। सर्वभक्तानां क्लेशहरं शुभकार्यकं नमोऽस्तु ते। नमस्तुभ्यं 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 नमोऽस्तु ते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तु ते। इन्द्रियाणां शामकं सूर्यभक्षकः नमोऽस्तु ते। अनेकरूपं गृहीत्वा देवपूजकः नमोऽस्तु ते। नमस्तुभ्यं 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 नमोऽस्तु ते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तु ते। पीडितानां रक्षकः सशक्तिकरणं नमोऽस्तु ते। भक्तानां रक्षकः असुरहन्ता नमोऽस्तु ते। नमस्तुभ्यं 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 नमोऽस्तु ते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तु ते। रावणस्य कुलविनाशकः वानरराजः नमोऽस्तु ते। सर्वव्याधिनाशकः अञ्जनीपुत्रः नमोऽस्तु ते। नमस्तुभ्यं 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 नमोऽस्तु ते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तु ते। लक्ष्मणस्य प्राणरक्षकः चतुर्पक्षीय नमोऽस्तु ते। अहङ्कारनाशकः वानरप्रमुख नमोऽस्तु ते। नमस्तुभ्यं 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 नमोऽस्तु